जय गुरुचरण स्वामिं जय मम शङ्करण। जय जय काञ्ची मठनिलयाखिल भक्तहृदय निलय भगवन् जय जय गुरुचरण। वटतरुमूलगत शम्भुर्विबुध प्रार्थनया अकृथामतिमवितुं जनतां त्वं ज्ञानदानविधया भुवने जय जय गुरुचरण। कलिमलमपहन्तुं देशिकजनिरहितोऽपि भवान् आर्या शिवगुरुपुत्रो जायत शङ्करनामयुतो दयया जय जय गुरुचरण। धर्मविलोपि जनं वैदिकपथनिहितमकुरुतां वैदिकपथनिहितमकुरुतां पूर्वं त्वद्वचनाद्गुहविधिजौ कर्मसु सक्तहृदौ प्रबलौ जय जय गुरुचरण। विद्याधिगम्य यतितां मातरमनुमान्य नर्मदातटे गोविन्दं गुरुमाश्रयथा भक्त्याचार्य जय जय गुरुचरण। उपनिषदं गीतां सूत्रं भाष्यभूष्यमकरोः सूत्रं भाष्यभूष्यमकरोः प्रकरणजातं स्तुतिनिवहमपि व्यक्तिशक्त्यपेक्षं चित्रं जय जय गुरुचरण। व्यासरूपविष्णुर्ब्रह्मा विश्वनाथ भगवान् त्वत्कृतमिदमभिनन्दितुमायन् गुरोस्त्रिमूर्तित्वं यस्मात् जय जय गुरुचरण। मीमांसा प्रभृतीन् आस्तिकवादान् वेदान्ते आस्तिकवादान् वेदान्ते पर्यवसानं गमयसि नास्तिकवादान् निर्मूलान् हरसा जय जय गुरुचरण। गिरिवरमधिरुह्य गिरिशं सह गिरिजं दृष्ट्वा लिङ्गपञ्चकं सुन्दरलहरीं प्राप्य समायातो भूमिं जय जय गुरुचरण। दिशो विजित्य स्वं कार्यं परमप्यवतारात् अनुवर्तयितुं मठेषु शुद्धान्ययोजय शिष्यान् शिष्टान् जय जय गुरुचरण। काञ्चीपुरयेत्य रत्नत्रयमन्दिररत्ने कामाक्षीं शमयन् श्रीचक्रं प्रतिष्ठाप्य लोकान् आविथ जय जय गुरुचरण। कामकोटिमेतां लोकक्षेमकृते श्रित्वा लोकक्षेमकृते श्रित्वा सर्वज्ञासनमारुह्य मठं शारदयाभिहितं व्यदधा जय जय गुरुचरण। शिष्याननुशिष्य तेजो वपुषा कामाक्षीं प्रविशन् सर्वव्यापकमस्याः करुणामूर्तित्वं प्राप्तो जय जय गुरुचरण। स्थूलधियां दयया दृश्ये श्राव्ये विश्वसतां शम्भोर्मूर्तिश्चरसि हि भुवने शम्भोर्मूर्तिश्चरसि हि भुवने शङ्करार्यरूपा शिष्यैर्जय जय गुरुचरण। शोकमोहभयगान् अस्मान् पालय दुश्चरितात्। दर्शय सुचरितमाचारय च त्वं त्रातान्धानां धीमन् जय जय गुरुचरण। त्वत्कीर्त्या जगति क्षेमं विन्दते हि तस्मात्, क्षेमं विन्दते हि तस्मात्। जय जय शङ्कर हर हर शङ्कर, जय जय शङ्कर हर हर शङ्कर। घोषपूर्णगगन शश्वत् जय जय गुरुचरण। सदाशिव ब्रह्म ज्ञाने प्राप्तं परकाष्ठाम् अपि गुरुचिन्तनपुलकितगात्रं गुरोर्महत्त्वं तत् सत्यं भक्तकेन गीतम्। जय जय गुरुचरण स्वामिन् जय मम शङ्करण। जय जय काञ्ची मठनिलयाखिल भक्तहृदय निलय भगवन् जय जय गुरुचरण, भगवन् जय जय गुरुचरण।